ॐ श्री गणेशाय नमः। अथ श्री देवी स्कन्दमाता स्तोत्रम्। या देवी सर्वभूतेषु स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। सिंहासनगता नित्यं पद्माश्रितकरद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्वनी। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहारूढा चतुर्भुजा स्कन्दमाता यशस्वनी। धवलवर्णा विशुद्धचक्रस्थिता पञ्चम दुर्गा त्रिनेत्रा अभयपद्मयुग्मकरां दक्षिण उरुपुत्रधरां भजे। पटाम्बरपरिधानां मृदुहास्या नानालङ्कारभूषिता मञ्जीरहारकेयूरकिङ्कणी रत्नकुण्डलधारिणी प्रफुल्लवदनां प्लवधरां कान्ता कपोलां पीनपयोधरां कमनीयां लावण्यां चारु त्रिवलिं नितम्बनीं नमामि स्कन्दमातरं स्कन्दधारिणीं समग्रतत्त्वसागरा अपारपारगहरां शशिप्रभां समुज्ज्वलां स्फुरच्छशाङ्कशेखरां ललाटरत्नभास्करां जगत्प्रदीप्तभास्करां महेन्द्रकश्यपार्चितां सनत्कुमारसंस्तुतां सुरासुरेन्द्रवन्दितां यथार्कनिर्मलाद्भुताम् अतर्करुचिरुबीजां विकारदोषवर्जितां मुमुक्षुभिर्विचिन्तितां विशेषतत्त्वमुचितां नानालङ्कारभूषितां मृगेन्द्रवाहनाग्रतां सुशुद्धतत्त्वतूषणां त्रिवेदमारभाषणां सुधार्मिकोऽप्यकारणीं सुरेन्द्रवैरिघातिनीं शुभां सुपुष्पमालिनीं सुवर्णकल्पशाखिनीं तमोन्धकारयामिनीं शिवस्वभावकामिनीं सहस्रसूर्यराजिकां धनञ्जयोग्रकारिकां सुशुद्धकालकन्दलां सुभृङ्गकृन्दमञ्जुलां प्रजायिनीं प्रजावतीं नमामि मातरं सतीं। स्वकर्मधारिणी गतिं हरिं प्रयच्छ पार्वतीम् अनन्तशक्तिकान्तिदां यशोत्थभुक्तिमुक्तिदां पुनः पुनर्जगद्धितां नमाम्यहं सुरार्चितां। जयेश्वरी त्रिलोचने प्रसीद देवी पाहि माम्। ऐं बीजालिका देवी पदयुग्मधरा परा हृदयं पातु सा देवी कार्तिकेययुता सती। श्रीं ह्रीं हुं ऐं देवी पूर्वस्यां पातु सर्वदा सर्वाङ्गमे सदा पातु स्कन्दमाता पुत्रप्रदा। वाणवाणामृते हुं फट् बीजसमन्विता उतरस्यां यथाग्रे च वारुणी निरतेवतु। इन्द्राणी भैरवी चैवा शीताङ्गी च संहारिणी सर्वदा पातु मां देवी चान्यान्यासु हि दिक्षु वै। या देवी सर्वभूतेषु स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। सिंहासनगता नित्यं पद्माश्रितकरद्वया। शुभदास्तु सदा देवी स्कन्दमाता यशस्वनी। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहारूढा चतुर्भुजा स्कन्दमाता यशस्वनी। धवलवर्णा विशुद्धचक्रस्थिता पञ्चम दुर्गा त्रिनेत्रा अभयपद्मयुग्मकरां दक्षिण उरुपुत्रधरां भजे। पटाम्बरपरिधानां मृदुहास्या नानालङ्कारभूषिता मञ्जीरहारकेयूरकिङ्कणी रत्नकुण्डलधारिणी। प्रफुल्लवदनां प्लवधरां कान्ता कपोलां पीनपयोधरां कमनीयां लावण्यां चारु त्रिबलिं नितम्बनीं। नमामि स्कन्दमातरं स्कन्दधारिणीं समग्रतत्त्वसागरा अपारपारगहरां शशिप्रभां समुज्ज्वलां स्फुरच्छसाङ्गशेखरां ललाटरत्नभास्करां जगत्प्रदीप्तभास्करां महेन्द्रकश्यपार्चितां सनत्कुमारसंस्तुतां सुरासुरेन्द्रवन्दितां यथार्कनिर्मलाद्भुताम् अतर्करुचिरुबीजां विकारदोषवर्जितां मुमुक्षुभिर्विचिन्तितां विशेषतत्त्वमुचितां नानालङ्कारभूषितां मृगेन्द्रवाहनाग्रतां सुशुद्धतत्त्वतूषणां त्रिवेदमारभाषणां सुधार्मिकोऽप्यकारणीं सुरेन्द्रवैरिघातिनीं शुभां सुपुष्पमालिनीं सुवर्णकल्पसाखिनीं तमोन्धकारयामिनीं शिवस्वभावकामिनीं सहस्रसूर्यराजिकां धनञ्जयोग्रकारिकां सुशुद्धकालकन्दलां सुभृङ्गकृन्दमञ्जुलां प्रजायिनीं प्रजावतीं नमामि मातरं सतीं। स्वकर्मधारिणी गतिं हरिं प्रयच्छ पार्वतीं अनन्तशक्तिकान्तिदां यशोत्थभुक्तिमुक्तिदां पुनः पुनर्जगद्धितां नमाम्यहं सुरार्चितां। जयेश्वरी त्रिलोचने प्रसीद देवी पाहि माम्। ऐं बीजालिका देवी पदयुग्मधरा परा हृदयं पातु सा देवी कार्तिकेययुता सती। श्रीं ह्रीं हुं ऐं देवी पूर्वस्यां पातु सर्वदा सर्वाङ्गमे सदा पातु स्कन्दमाता पुत्रप्रदा। वाणवाणामृते हुं फट् बीजसमन्विता उतरस्यां यथाग्रे च वारुणी निरतेवतु। इन्द्राणी भैरवी चैवा शीताङ्गी च संहारिणी सर्वदा पातु मां देवी चान्यान्यासु हि दिक्षु वै। या देवी सर्वभूतेषु स्कन्दमाता रूपेण संस्थिता नमस्तस्यै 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 नमो नमः। सिंहासनगता नित्यं पद्माश्रितकरद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्वनी। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहारूढा चतुर्भुजा स्कन्दमाता यशस्वनी। धवलवर्णा विशुद्धचक्रस्थिता पञ्चम दुर्गा त्रिनेत्रा अभयपद्मयुग्मकरां दक्षिण उरुपुत्रधरां भजे। पटाम्बरपरिधाना मृदुहास्या नानालङ्कारभूषिता। मञ्जीरहारकेयूरकिङ्कणी रत्नकुण्डलधारिणी। प्रफुल्लवदनां प्लवधरां कान्ता कपोलां पीनपयोधरां। कमनीयां लावण्यां चारु त्रिबलिं नितम्बनीं। नमामि स्कन्दमातरं स्कन्दधारिणीं। समग्रतत्त्वसागरा अपारपारगहरां। शशिप्रभां समुज्ज्वलां स्फुरच्छशाङ्गशेखरां। ललाटरत्नभास्करां जगत्प्रदीप्तभास्करां। महेन्द्रकश्यपार्चितां सनत्कुमारसंस्तुतां। सुरासुरेन्द्रवन्दितां यथार्कनिर्मलाद्भुतां। अतर्करुचिरुबीजां विकारदोषवर्जितां। मुमुक्षुभिर्विचिन्तितां विशेषतत्त्वमुचितां। नानालङ्कारभूषितां मृगेन्द्रवाहनाग्रतां। सुशुद्धतत्त्वतूषणां त्रिवेदमारभाषणां। सुधार्मिकोऽप्यकारणीं सुरेन्द्रवैरिघातिनीं। शुभां सुपुष्पमालिनीं सुवर्णकल्पशाखिनीं। तमोन्धकारयामिनीं शिवस्वभावकामिनीं। सहस्रसूर्यराजिकां धनञ्जयोग्रकारिकां। सुशुद्धकालकन्दलां सुभृङ्गकृन्दमञ्जुलां। प्रजायिनीं प्रजावतीं नमामि मातरं सतीं। स्वकर्मधारिणी गतिं हरिं प्रयच्छ पार्वतीं। अनन्तशक्तिकान्तिदां यशोत्थभुक्तिमुक्तिदां। पुनः पुनर्जगद्धितां नमाम्यहं सुरार्चितां। जयेश्वरी त्रिलोचने प्रसीद देवी पाहि माम्। ऐं बीजालिका देवी पदयुग्मधरा परा। हृदयं पातु सा देवी कार्तिकेययुता सती। श्रीं ह्रीं हुं ऐं देवी पूर्वस्यां पातु सर्वदा। सर्वाङ्गमे सदा पातु स्कन्दमाता पुत्रप्रदा। वाणवाणामृते हुं फट् बीजसमन्विता। उतरस्यां यथाग्रे च वारुणी निरतेवतु। इन्द्राणी भैरवी चैवा शीताङ्गी च संहारिणी। सर्वदा पातु मां देवी चान्यान्यासु हि दिक्षु वै। या देवी सर्वभूतेषु स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। सिंहासनगता नित्यं पद्माश्रितकरद्वया। शुभदास्तु सदा देवी स्कन्दमाता यशस्वनी। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां। सिंहारूढा चतुर्भुजा स्कन्दमाता यशस्वनी। धवलवर्णा विशुद्धचक्रस्थिता पञ्चम दुर्गा त्रिनेत्रा। अभयपद्मयुग्मकरां दक्षिण उरुपुत्रधरां भजे। पटाम्बरपरिधाना मृदुहास्या नानालङ्कारभूषिता। मञ्जीरहारकेयूरकिङ्कणी रत्नकुण्डलधारिणी। प्रफुल्लवदनां प्लवधरां कान्ता कपोलां पीनपयोधरां। कमनीयां लावण्यां चारु त्रिबलिं नितम्बनीं। नमामि स्कन्दमातरं स्कन्दधारिणीं। समग्रतत्त्वसागरा अपारपारगहरां शशिप्रभां समुज्ज्वलां स्फुरच्छशाङ्कशेखरां ललाटरत्नभास्करां जगत्प्रदीप्तभास्करां महेन्द्रकश्यपार्चितां सनत्कुमारसंस्तुतां सुरासुरेन्द्रवन्दितां यथार्कनिर्मलाद्भुताम् अतर्करुचिरुबीजां विकारदोषवर्जितां मुमुक्षुभिर्विचिन्तितां विशेषतत्त्वमुचितां नानालङ्कारभूषितां मृगेन्द्रवाहनाग्रतां सुशुद्धतत्त्वतूषणां त्रिवेदमारभाषणां सुधार्मिकोऽप्यकारणीं सुरेन्द्रवैरिघातिनीं शुभां सुपुष्पमालिनीं सुवर्णकल्पशाखिनीं तमोन्धकारयामिनीं शिवस्वभावकामिनीं सहस्रसूर्यराजिकां धनञ्जयोग्रकारिकां सुशुद्धकालकन्दलां सुभृङ्गकृन्दमञ्जुलां प्रजायिनीं प्रजावतीं नमामि मातरं सतीं स्वकर्मधारिणी गतिं हरिं प्रयच्छ पार्वतीम् अनन्तशक्तिकान्तिदां यशोत्थभुक्तिमुक्तिदां पुनः पुनर्जगद्धितां नमाम्यहं सुरार्चितां। जयेश्वरी त्रिलोचने प्रसीद देवी पाहि माम्। ऐं बीजालिका देवी पदयुग्मधरा परा हृदयं पातु सा देवी कार्तिकेययुता सती। श्रीं ह्रीं हुं ऐं देवी पूर्वस्यां पातु सर्वदा सर्वाङ्गमे सदा पातु स्कन्दमाता पुत्रप्रदा। वाणवाणामृते हुं फट् बीजसमन्विता उतरस्यां यथाग्रे च वारुणी निरतेवतु। इन्द्राणी भैरवी चैवा शीताङ्गी च संहारिणी सर्वदा पातु मां देवी चान्यान्यासु हि दिक्षु वै। या देवी सर्वभूतेषु स्कन्दमाता रूपेण संस्थिता नमस्तस्यै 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 नमो नमः। सिंहासनगता नित्यं पद्माश्रितकरद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्वनी। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहारूढा चतुर्भुजा स्कन्दमाता यशस्वनी। धवलवर्णा विशुद्धचक्रस्थिता पञ्चम दुर्गा त्रिनेत्रा अभयपद्मयुग्मकरां दक्षिण उरुपुत्रधरां भजे। पटाम्बरपरिधानां मृदुहास्या नानालङ्कारभूषिता मञ्जीरहारकेयूरकिङ्कणी रत्नकुण्डलधारिणी प्रफुल्लवदनां प्लवधरां कान्ता कपोलां पीनपयोधरां कमनीयां लावण्यां चारु त्रिबलिं नितम्बनीं नमामि स्कन्दमातरं स्कन्दधारिणीं समग्रतत्त्वसागरा अपारपारगहरां शशिप्रभां समुज्ज्वलां स्फुरच्छशाङ्कशेखरां ललाटरत्नभास्करां जगत्प्रदीप्तभास्करां महेन्द्रकश्यपार्चितां सनत्कुमारसंस्तुतां सुरासुरेन्द्रवन्दितां यथार्कनिर्मलाद्भुताम् अतर्करुचिरुबीजां विकारदोषवर्जितां मुमुक्षुभिर्विचिन्तितां विशेषतत्त्वमुचितां नानालङ्कारभूषितां मृगेन्द्रवाहनाग्रतां सुशुद्धतत्त्वतोषणां त्रिवेदमारभाषणां सुधार्मिकोऽप्यकारणीं सुरेन्द्रवैरिघातिनीं शुभां सुपुष्पमालिनीं सुवर्णकल्पशाखिनीं तमोन्धकारयामिनीं शिवस्वभावकामिनीं सहस्रसूर्यराजिकां धनञ्जयोग्रकारिकां सुशुद्धकालकन्दलां सुभृङ्गकृन्दमञ्जुलां प्रजायिनीं प्रजावतीं नमामि मातरं सतीं स्वकर्मधारिणी गतिं हरिं प्रयच्छ पार्वतीम् अनन्तशक्तिकान्तिदां यशोत्थभुक्तिमुक्तिदां पुनः पुनर्जगद्धितां नमाम्यहं सुरार्चितां। जयेश्वरी त्रिलोचने प्रसीद देवी पाहि माम्। ऐं बीजालिका देवी पदयुग्मधरा परा हृदयं पातु सा देवी कार्तिकेययुता सती। श्रीं ह्रीं हुं ऐं देवी पूर्वस्यां पातु सर्वदा सर्वाङ्गमे सदा पातु स्कन्दमाता पुत्रप्रदा। वाणवाणामृते हुं फट् बीजसमन्विता उतरस्यां यथाग्रे च वारुणी निरतेवतु। इन्द्राणी भैरवी चैवा शीताङ्गी च संहारिणी सर्वदा पातु मां देवी चान्यान्यासु हि दिक्षु वै। या देवी सर्वभूतेषु स्कन्दमाता रूपेण संस्थिता नमस्तस्यै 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 नमो नमः। सिंहासनगता नित्यं पद्माश्रितकरद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्वनी। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहारूढा चतुर्भुजा स्कन्दमाता यशस्वनी। धवलवर्णा विशुद्धचक्रस्थिता पञ्चम दुर्गा त्रिनेत्रा अभयपद्मयुग्मकरां दक्षिण उरुपुत्रधरां भजे। पटाम्बरपरिधानां मृदुहास्या नानालङ्कारभूषिता मञ्जीरहारकेयूरकिङ्कणी रत्नकुण्डलधारिणी प्रफुल्लवदनां प्लवधरां कान्ता कपोलां पीनपयोधरां कमनीयां लावण्यां चारु त्रिबलिं नितम्बनीं नमामि स्कन्दमातरं स्कन्दधारिणीं। समग्रतत्त्वसागरा अपारपारगहरां शशिप्रभां समुज्ज्वलां स्फुरच्छसाङ्गशेखरां ललाटरत्नभास्करां जगत्प्रदीप्तभास्करां महेन्द्रकश्यपार्चितां सनत्कुमारसंस्तुतां सुरासुरेन्द्रवन्दितां यथार्कनिर्मलाद्भुतां अतर्करुचिरुबीजां विकारदोषवर्जितां मुमुक्षुभिर्विचिन्तितां विशेषतत्त्वमुचितां नानालङ्कारभूषितां मृगेन्द्रवाहनाग्रतां सुशुद्धतत्त्वतोषणां त्रिवेदमारभाषणां सुधार्मिकोऽप्यकारणीं सुरेन्द्रवैरिघातिनीं शुभां सुपुष्पमालिनीं सुवर्णकल्पशाखिनीं। तमोन्धकारयामिनीं शिवस्वभावकामिनीं सहस्रसूर्यराजिकां धनञ्जयोग्रकारिकां सुशुद्धकालकन्दलां सुभृङ्गकृन्दमञ्जुलां प्रजायिनीं प्रजावतीं नमामि मातरं सतीं। स्वकर्मधारिणी गतिं हरिं प्रयच्छ पार्वतीम् अनन्तशक्तिकान्तिदां यशोत्थभुक्तिमुक्तिदां पुनः पुनर्जगद्धितां नमाम्यहं सुरार्चितां। जयेश्वरी त्रिलोचने प्रसीद देवि पाहि माम्। ऐं बीजालिका देवी पदयुग्मधरा परा हृदयं पातु सा देवी कार्तिकेययुता सती। श्रीं ह्रीं हुं ऐं देवी पूर्वस्यां पातु सर्वदा सर्वाङ्गमे सदा पातु स्कन्दमाता पुत्रप्रदा। वाणवाणामृते हुं फट् बीजसमन्विता उतरस्यां यथाग्रे च वारुणी निरतेवतु। इन्द्राणी भैरवी चैवा शीताङ्गी च संहारिणी सर्वदा पातु मां देवी चान्यान्यासु हि दिक्षु वै। या देवी सर्वभूतेषु स्कन्दमाता रूपेण संस्थिता नमस्तस्यै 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 नमो नमः। सिंहासनगता नित्यं पद्माश्रितकरद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्वनी। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहारूढा चतुर्भुजा स्कन्दमाता यशस्वनी। धवलवर्णा विशुद्धचक्रस्थिता पञ्चम दुर्गा त्रिनेत्रा अभयपद्मयुग्मकरां दक्षिण उरुपुत्रधरां भजे। पटाम्बरपरिधानां मृदुहास्या नानालङ्कारभूषिता मञ्जीरहारकेयूरकिङ्कणी रत्नकुण्डलधारिणी प्रफुल्लवदनां प्लवधरां कान्ता कपोलां पीनपयोधरां कमनीयां लावण्यां चारु त्रिबलिं नितम्बनीं नमामि स्कन्दमातरं स्कन्दधारिणीं। समग्रतत्त्वसागरा अपारपारगहरां शशिप्रभां समुज्ज्वलां स्फुरच्छसाङ्गशेखरां ललाटरत्नभास्करां जगत्प्रदीप्तभास्करां महेन्द्रकश्यपार्चितां सनत्कुमारसंस्तुतां सुरासुरेन्द्रवन्दितां यथार्कनिर्मलाद्भुतां अतर्करुचिरुबीजां विकारदोषवर्जितां मुमुक्षुभिर्विचिन्तितां विशेषतत्त्वमुचितां नानालङ्कारभूषितां मृगेन्द्रवाहनाग्रतां सुशुद्धतत्त्वतोषणां त्रिवेदमारभाषणां सुधार्मिकोऽप्यकारणीं सुरेन्द्रवैरिघातिनीं शुभां सुपुष्पमालिनीं सुवर्णकल्पशाखिनीं तमोन्धकारयामिनीं शिवस्वभावकामिनीं सहस्रसूर्यराजिकां धनञ्जयोग्रकारिकां सुशुद्धकालकन्दलां सुभृङ्गकृन्दमञ्जुलां प्रजायिनीं प्रजावतीं नमामि मातरं सतीं। स्वकर्मधारिणी गतिं हरिं प्रयच्छ पार्वतीम्। अनन्तशक्तिकान्तिदां यशोत्थभुक्तिमुक्तिदां पुनः पुनर्जगद्धितां नमाम्यहं सुरार्चिताम्। जयेश्वरी त्रिलोचने प्रसीद देवि पाहि माम्। ऐं बीजालिका देवी पदयुग्मधरा परा हृदयं पातु सा देवी कार्तिकेययुता सती। श्रीं ह्रीं हुं ऐं देवी पूर्वस्यां पातु सर्वदा सर्वाङ्गमे सदा पातु स्कन्दमाता पुत्रप्रदा। वाणवाणामृते हुं फट् बीजसमन्विता उतरस्यां यथाग्रे च वारुणी निरतेवतु। इन्द्राणी भैरवी चैवा शीताङ्गी च संहारिणी सर्वदा पातु मां देवी चान्यान्यासु हि दिक्षु वै। या देवी सर्वभूतेषु स्कन्दमाता रूपेण संस्थिता नमस्तस्यै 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 नमो नमः। सिंहासनगता नित्यं पद्माश्रितकरद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्वनी। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहारूढा चतुर्भुजा स्कन्दमाता यशस्वनी। धवलवर्णा विशुद्धचक्रस्थिता पञ्चम दुर्गा त्रिनेत्रा अभयपद्मयुग्मकरां दक्षिण उरुपुत्रधरां भजे। पटाम्बरपरिधानां मृदुहास्या नानालङ्कारभूषिता मञ्जीरहारकेयूरकिङ्कणी रत्नकुण्डलधारिणी प्रफुल्लवदनां प्लवधरां कान्ता कपोलां पीनपयोधरां कमनीयां लावण्यां चारु त्रिबलिं नितम्बनीं नमामि स्कन्दमातरं स्कन्दधारिणीं समग्रतत्त्वसागरा अपारपारगहरां शशिप्रभां समुज्ज्वलां स्फुरच्छसाङ्गशेखरां ललाटरत्नभास्करां जगत्प्रदीप्तभास्करां महेन्द्रकश्यपार्चितां सनत्कुमारसंस्तुतां सुरासुरेन्द्रवन्दितां यथार्कनिर्मलाद्भुतां अतर्करुचिरुबीजां विकारदोषवर्जितां मुमुक्षुभिर्विचिन्तितां विशेषतत्त्वमुचितां नानालङ्कारभूषितां मृगेन्द्रवाहनाग्रतां सुशुद्धतत्त्वतूषणां त्रिवेदमारभाषणां सुधार्मिकोऽप्यकारणीं सुरेन्द्रवैरिघातिनीं शुभां सुपुष्पमालिनीं सुवर्णकल्पसाखिनीं तमोन्धकारयामिनीं शिवस्वभावकामिनीं सहस्रसूर्यराजिकां धनञ्जयोग्रकारिकां सुशुद्धकालकन्दलां सुभृङ्गकृन्दमञ्जुलां प्रजायिनीं प्रजावतीं नमामि मातरं सतीं। स्वकर्मधारिणी गतिं हरिं प्रयच्छ पार्वतीं अनन्तशक्तिकान्तिदां यशोत्थभुक्तिमुक्तिदां पुनः पुनर्जगद्धितां नमाम्यहं सुरार्चिताम्। जयेश्वरी त्रिलोचने प्रसीद देवि पाहि माम्। ऐं बीजालिका देवी पदयुग्मधरा परा हृदयं पातु सा देवी कार्तिकेययुता सती। श्रीं ह्रीं हुं ऐं देवी पूर्वस्यां पातु सर्वदा। सर्वाङ्गमे सदा पातु स्कन्दमाता पुत्रप्रदा। वाणवाणामृते हुं फट् बीजसमन्विता उतरस्यां यथाग्रे च वारुणी निरृतेवतु। इन्द्राणी भैरवी चैवा शीताङ्गी च संहारिणी सर्वदा पातु मां देवी चान्यान्यासु हि दिक्षु वै। या देवी सर्वभूतेषु स्कन्दमाता रूपेण संस्थिता नमस्तस्यै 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 नमो नमः। सिंहासनगता नित्यं पद्माश्रितकरद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्वनी। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहारूढा चतुर्भुजा स्कन्दमाता यशस्वनी। धवलवर्णा विशुद्धचक्रस्थिता पञ्चम दुर्गा त्रिनेत्रा अभयपद्मयुग्मकरां दक्षिण उरुपुत्रधरां भजे। पटाम्बरपरिधानां मृदुहास्या नानालङ्कारभूषिता मञ्जीरहारकेयूरकिङ्कणी रत्नकुण्डलधारिणी प्रफुल्लवदनां प्लवधरां कान्ता कपोलां पीनपयोधरां कमनीयां लावण्यां चारु त्रिबलिं नितम्बनीं नमामि स्कन्दमातरं स्कन्दधारिणीं समग्रतत्त्वसागरा अपारपारगहरां शशिप्रभां समुज्ज्वलां स्फुरच्छसाङ्गशेखरां ललाटरत्नभास्करां जगत्प्रदीप्तभास्करां महेन्द्रकश्यपार्चितां सनत्कुमारसंस्तुतां सुरासुरेन्द्रवन्दितां यथार्कनिर्मलाद्भुतां अतर्करुचिरुबीजां विकारदोषवर्जितां मुमुक्षुभिर्विचिन्तितां विशेषतत्त्वमुचितां नानालङ्कारभूषितां मृगेन्द्रवाहनाग्रतां सुशुद्धतत्त्वतूषणां त्रिवेदमारभाषणां सुधार्मिकोऽप्यकारणीं सुरेन्द्रवैरिघातिनीं शुभां सुपुष्पमालिनीं सुवर्णकल्पशाखिनीं तमोन्धकारयामिनीं शिवस्वभावकामिनीं सहस्रसूर्यराजिकां धनञ्जयोग्रकारिकां सुशुद्धकालकन्दलां सुभृङ्गकृन्दमञ्जुलां प्रजायिनीं प्रजावतीं नमामि मातरं सतीं। स्वकर्मधारिणी गतिं हरिं प्रयच्छ पार्वतीम् अनन्तशक्तिकान्तिदां यशोत्थभुक्तिमुक्तिदां पुनः पुनर्जगद्धितां नमाम्यहं सुरार्चितां। जयेश्वरी त्रिलोचने प्रसीद देवी पाहि माम्। ऐं बीजालिका देवी पदयुग्मधरा परा हृदयं पातु सा देवी कार्तिकेययुता सती। श्रीं ह्रीं हुं ऐं देवी पूर्वस्यां पातु सर्वदा सर्वाङ्गमे सदा पातु स्कन्दमाता पुत्रप्रदा। वाणवाणामृते हुं फट् बीजसमन्विता उतरस्यां यथाग्रे च वारुणी निरृतेवतु। इन्द्राणी भैरवी चैवा शीताङ्गी च संहारिणी सर्वदा पातु मां देवी चान्यान्यासु हि दिक्षु वै। या देवी सर्वभूतेषु स्कन्दमातारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। सिंहासनगता नित्यं पद्माश्रितकरद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्वनी। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहारूढा चतुर्भुजा स्कन्दमाता यशस्वनी। धवलवर्णा विशुद्धचक्रस्थिता पञ्चम दुर्गा त्रिनेत्रा अभयपद्मयुग्मकरां दक्षिण उरुपुत्रधरां भजे। पटाम्बरपरिधाना मृदुहास्या नानालङ्कारभूषिता मञ्जीरहारकेयूरकिङ्कणी रत्नकुण्डलधारिणी। प्रफुल्लवदनां प्लवधरां कान्ता कपोलां पीनपयोधरां कमनीयां लावण्यां चारु त्रिबलिं नितम्बनीं। नमामि स्कन्दमातरं स्कन्दधारिणीं समग्रतत्त्वसागरा अपारपारगहरां शशिप्रभां समुज्ज्वलां स्फुरच्छसाङ्गशेखरां ललाटरत्नभास्करां जगत्प्रदीप्तभास्करां महेन्द्रकश्यपार्चितां सनत्कुमारसंस्तुतां सुरासुरेन्द्रवन्दितां यथार्कनिर्मलाद्भुताम् अतर्करुचिरुबीजां विकारदोषवर्जितां मुमुक्षुभिर्विचिन्तितां विशेषतत्त्वमुचितां नानालङ्कारभूषितां मृगेन्द्रवाहनाग्रतां सुशुद्धतत्त्वतोषणां त्रिवेदमारभाषणां सुधार्मिकोऽप्यकारणीं सुरेन्द्रवैरिघातिनीं शुभां सुपुष्पमालिनीं सुवर्णकल्पशाखिनीं तमोन्धकारयामिनीं शिवस्वभावकामिनीं सहस्रसूर्यराजिकां धनञ्जयोग्रकारिकां सुशुद्धकालकन्दलां सुभृङ्गकृन्दमञ्जुलां प्रजायिनीं प्रजावतीं नमामि मातरं सतीं। स्वकर्मधारिणी गतिं हरिं प्रयच्छ पार्वतीम् अनन्तशक्तिकान्तिदां यशोत्थभुक्तिमुक्तिदां पुनः पुनर्जगद्धितां नमाम्यहं सुरार्चितां। जयेश्वरी त्रिलोचने प्रसीद देवी पाहि माम्। ऐं बीजालिका देवी पदयुग्मधरा परा हृदयं पातु सा देवी कार्तिकेययुता सती। श्रीं ह्रीं हुं ऐं देवी पूर्वस्यां पातु सर्वदा सर्वाङ्गमे सदा पातु स्कन्दमाता पुत्रप्रदा। वाणवाणामृते हुं फट् बीजसमन्विता उतरस्यां यथाग्रे च वारुणी निरतेवतु। इन्द्राणी भैरवी चैवा शीताङ्गी च संहारिणी सर्वदा पातु मां देवी चान्यान्यासु हि दिक्षु वै। या देवी सर्वभूतेषु स्कन्दमाता रूपेण संस्थिता नमस्तस्यै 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 नमो नमः। सिंहासनगता नित्यं पद्माश्रितकरद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्वनी। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहारूढा चतुर्भुजा। स्कन्दमाता यशस्वनी। धवलवर्णा विशुद्धचक्रस्थिता पञ्चम दुर्गा त्रिनेत्रा। अभयपद्मयुग्मकरां दक्षिण उरुपुत्रधरां भजे। पटाम्बरपरिधानां मृदुहास्या नानालङ्कारभूषिता। मञ्जीरहारकेयूरकिङ्कणी रत्नकुण्डलधारिणी। प्रफुल्लवदनां प्लवधरां कान्ता कपोलां पीनपयोधरां। कमनीयां लावण्यां चारु त्रिबलिं नितम्बनीं। नमामि स्कन्दमातरं स्कन्दधारिणीं। समग्रतत्त्वसागरा अपारपारगहरां। शशिप्रभां समुज्ज्वलां स्फुरच्छशाङ्गशेखरां। ललाटरत्नभास्करां जगत्प्रदीप्तभास्करां। महेन्द्रकश्यपार्चितां सनत्कुमारसंस्तुतां। सुरासुरेन्द्रवन्दितां यथार्कनिर्मलाद्भुतां। अतर्करुचिरुबीजां विकारदोषवर्जितां। मुमुक्षुभिर्विचिन्तितां विशेषतत्त्वमुचितां। नानालङ्कारभूषितां मृगेन्द्रवाहनाग्रतां। सुशुद्धतत्त्वतूषणां त्रिवेदमारभाषणां। सुधार्मिकोऽप्यकारणीं सुरेन्द्रवैरिघातिनीं। शुभां सुपुष्पमालिनीं सुवर्णकल्पशाखिनीं। तमोन्धकारयामिनीं शिवस्वभावकामिनीं। सहस्रसूर्यराजिकां धनञ्जयोग्रकारिकां। सुशुद्धकालकन्दलां सुभृङ्गकृन्दमञ्जुलां। प्रजायिनीं प्रजावतीं नमामि मातरं सतीं। स्वकर्मधारिणी गतिं हरिं प्रयच्छ पार्वतीं। अनन्तशक्तिकान्तिदां यशोत्थभुक्तिमुक्तिदां। पुनः पुनर्जगद्धितां नमाम्यहं सुरार्चितां। जयेश्वरी त्रिलोचने प्रसीद देवी पाहि माम्। ऐं बीजालिका देवी पदयुग्मधरा परा। हृदयं पातु सा देवी कार्तिकेययुता सती। श्रीं ह्रीं हुं ऐं देवी पूर्वस्यां पातु सर्वदा। सर्वाङ्गमे सदा पातु स्कन्दमाता पुत्रप्रदा। वाणवाणामृते हुं फट् बीजसमन्विता। उतरस्यां यथाग्रे च वारुणी निरतेवतु। इन्द्राणी भैरवी चैवा शीताङ्गी च संहारिणी। सर्वदा पातु मां देवी चान्यान्यासु हि दिक्षु वै।